ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಸ್ಥೂಲಕಾಯ ಮಹಾವೀರ ಮುಂತಾದವುಗಳು ಶ್ರೀ ನರಸಿಂಹದೇವರ ಕೆಲವು ನಾಮಗಳು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ನರಸಿಂಹದೇವರ ದೇವರ ನರಸಿಂಹ ಸಂಸ್ತುತಿ ಅನ್ನುವ ಸ್ತೋತ್ರದ ಸಾಲೊಂದನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಸಾಲನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಂಕಟಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಸಕಲ ದುಃಖ ಜೀವನದಿಂದ ಹೊರಗೆ ಓಡಿ ಹೋಗುತ್ತದೆ ಸರ್ವ ಭಯ ನಿವಾರಣೆಯಾಗುತ್ತದೆ ಸಕಲ ಐಶ್ವರ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಸಂಕಷ್ಟಗಳು ದೂರ ಓಡುತ್ತವೆ ಈ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡುವಾಗ ಮನಸ್ಸಿನಲ್ಲಿ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹದೇವರ ಸ್ವರೂಪವನ್ನು ನೆನಪಿಸಿಕೊಳ್ಳಿ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಬಂಧುಗಳೇ ಈ ಮನೆಮದ್ದು ಮಲಬದ್ಧತೆಯ ಸಮಸ್ಯೆಯನ್ನು ದೂರ ಮಾಡುತ್ತದೆ ಇದು ಅತ್ಯಂತ ಸರಳ ಮನೆಮದ್ದು ನಾರಿನಾಂಶದ ಕೊರತೆಯು ಮಲಬದ್ಧತೆಯ ಹಲವಾರು ಕಾರಣಗಳಲ್ಲಿ ಒಂದು ಹಾಗಾಗಿ ಊಟದಲ್ಲಿ ಸೊಪ್ಪುಗಳಿಂದ ಮಾಡಿದ ಪಲ್ಯವನ್ನು ಆದಷ್ಟು ಹೆಚ್ಚು ಸೇವಿಸಿ ಏಕೆಂದರೆ ಸೊಪ್ಪುಗಳಲ್ಲಿ ನಾರಿನಾಂಶ ಹೆಚ್ಚು ಪ್ರಮಾಣದಲ್ಲಿರುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ನರಸಿಂಹಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्तूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्तूलकायम् स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुहुः स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायं महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायं महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायं महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्तूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः भद्रमाद्यन्तवासं स्थूलकायम् मुहुः भद्रमाद्यन्तवासम् भजेऽहम्मुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेऽहम्मुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् भजेऽहम्मुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकाय॑ महावीरमैश्वर्यम् भद्रमाद्यन्तवासं भजेऽहम्मुहुः स्थूलकायं महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् स्थूलकायं स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् भजेऽहम्मुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुहुः स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुः स्तूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुहुः स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् मुहुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुः स्थूलकाय॑ महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः भद्रमाद्यन्तवासं महावीरमैश्वर्यदम् मुहुः भजेऽहम्मुहुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेहम्मुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् <laughs> महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्तूलकायम् स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुहुः स्थूलकाय महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेहम्मुः स्थूलकायम् भद्रमाद्यन्तवासं भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासं भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम्मुहुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेहम्मुः स्थूलकायम् महावीरमैश्वर्यदम् भद्रमाद्यन्तवासम् भजेऽहम् मुहुः